मामि नारायणपादपङ्गजं करोमि नारायणपूजनं सदा वदामि नारायण स्मरामि नारायणतत्त्वमव्ययम् ॐ शिगिरिशिखराग्रे दिव्यपद्मासनस्तं वरदमवयहस्तं पावविद्धुं सपादम् सुजननिकरसेव्यम् चारुकारुण्यनेत्रम् कलिकलुषविनाशम् नौमि नारायणाख्यम् ॐ अन्यथा शरणं नास्ति त्वमेव शरणं ममा तस्माद् कारुण्यभावेन रक्ष दक्षरक्षमहागुरो लक्ष लक्ष महागुरो ॐ असदोमासद्गमय तमसोर्मा ज्योतिर्गमय मृत्योर्मा अमृतं गमय लोका लोकासमस्तासुगिनो भवन्तु लोकासमस्तासुगिनो भवन्तु लोकासमस्ता सुखिनो भवन्तु ॐ कायेन वाचा मनसेन्द्रियर्व बुद्ध्यात्मना वा प्रकृतेस्वभावात् करोमि यद्य सकलं वरस्मै नारायणायैदि समर्पयामि ॐ श्रीनारायणायैदि समर्पयामि ॐ सर्वं श्रीनारायणायति समर्पयामि ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्छ्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते ॐ शान्ति शान्ति ॐ अन्तर्ज्यो